आक्राञ्चा वाह्यमानं पसुमिव हरिणा वाहको ग्रोहरीणां भ्राम्यन्तं पक्षपाता जगति समरुचि सर्वकर्म एकसाक्षी क्षेत्रं नेत्रश्रुतेनाम अवजयति वयो ज्येष्ठ भावे samepi तेनाम धाम नाम निधिर्यः सदभव सभवदघनुतेन तत्ताघैदूर दूरनम्रेन नम, विनय तोीक्षिता सिद्धसाध्य साझ्यं सारधिव दश शतरु सातिक कौर आपीय प्रेत प्रातरव प्रतत हिमपय सेदु भानु युग्रे जीड़ितृशंसते पृष्ठ मुञ्चन्दस्मिन् दिनादौ दिनगमसमये संहरच स्वतन्त्र स्तोत्रप्रख्यातवी विरत हरिपदा क्रान्तिबद्धाभियोगः कालोत्कर्षाल्लघुत्वं प्रसवमधिपतो योजयन्यो विजा द्विजानाम् सेवाप्रि प्रीतेन पूष्णा स्वसम इव कृतस्त्रायतां सोरुणो वः स्या तस्यामालतायाः परशुरिवतमोरण्यवह्नेरिवाचिः प्राच्येवाग्रे ग्रहीतुं ग्रहकुमुदवनं द्रागुदस्तो ग्रहस्थः ऐक्यं भिन्धुभूम्योरवधिरिव विधातेव वा विश्वप्रबोधम् वाहानां वो विनेता व्यपनयतु विपन्ना मदा पौरस्त्यस्तोदय पौरस्य स्तोयधत्तोः पवन इव पतपावकस्यावधूमो विश्वस्येवादिसर्गः प्रणव इव परं पावनो वेदरासेः सन्ध्या नृच्छोत्सवेच्छोरिव मदनरन् रिपुर्नन्दिनादिनिनादः सौरस्याग्रे सुखं वो वितरतु विनता पर्याप्तं तप्तजामे करकटकतटे क्लिष्ट सीतेतरां सा वासीदस्यन्दनासा चन्दनाश्वानुकृतिमरकते पद्मरागायमाणः यस्योत्कर्षां विभूषां कुरुतैव कुलक्ष्माभृति सस्यदि मेरो रेनांस्यह्नाय दूरं गमयत स गुरुः काद्रिवे नीत्वा स्वप्तकक्ष्या इव इव नियमवशं वेत्रकल्पप्रतोदां कल्पप्रतो धां तस्य रासा वितरजन इवोत्सारिते दूरभाजी पूर्वं पुष्पृष्टो रथस्य क्षिषिभृ क्षितिवृदधिपतीं ब्रुद, दर्शयन् स्त्रायताम्बां स्त्रैलोक्यास्तानदानो जतदिवसपते प्राप्प्रतिहरपालहा वज्रंजात विकासी क्षण कमलवन भासी न भासी वह प्रातम नाश्वा नयम महिषम राक्षसा वीक्षितास्ता सप्तें सिंच प्रतेत पवन भव जव भज जव विपे वेदितस्व वंदे सर्वे सर्वे जल प्रति पा, प्रतिदिशमिपाधिपा पृष्णो गरी पृष्णो पासानाशान्तपालादरुणवरुणतोमाग्रहिः प्रग्रहार्धं तृष्णां कृष्णस्य चक्रे जहि नैरधो याति मेनैकचक्रः योक्तुं युग्यं किमुच्चैः श्रवसमभिलष अष्टमं वृत्तशत्रो सत्तान्यापेक्ष विश्वो प्रकृतिरिति अभिरभिः शास्त्रियं सोवताद्वहा नो मूर्च्छा छिन्नवाञ्छः श्रमविवश वपुर्नैव नाप्यास्यशोषी पाण्डः पध्येतराणि क्षपयतु भवतां पास्वतो ग्रेसरः <coughs> सहा यः संसृच्छत्रिलोकी मटतिपटुतरेतमान्यो स्तप्यमानो मयूखे राराधारामरेखामिवहरितमणिश्यामलाम् अश्वपङ्क्तिम्